चरकसंहिता विमानस्थानं द्वितीयोऽध्यायः। त्रिविधकुक्षीयविमानम्। अथातस्त्रिविधकुक्षीयं विमानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। त्रिविधं कुक्षौ स्थापयेदवकाशांशम् आहारस्य आहारमुपयुञ्जानः तद्यथा एकमवकाशांशं मूर्तानाम् आहारविकाराणाम्, एकं द्रवाणाम्, एकं पुनर्वातपित्तश्लेष्मणाम्, एतावतीं हि आहारमात्राम् उपयुञ्जानो न अमात्राहारजं किञ्चिदशुभं प्राप्नोति। न च केवलं मात्रावत्वादेवाहारस्य कृत्स्नमाहारफलसौष्ठवमवाप्तुं शक्यं प्रकृत्यादीनाम् अष्टानाम् आहारविधिविशेषायतनानां प्रविभक्तफलत्वात्। तत्रायं तावदाहारराशिमधिकृत्य मात्रामात्राफलविनिश्चयार्थः प्रकृतः। एतावानेव हि आहारराशिविधिविकल्पो यावन्मात्रावत्वममात्रावत्वं च। तत्र मात्रावत्वं पूर्वमुद्दिष्टं कुक्ष्यंशविभागेन तद्भूयो विस्तरेणानुव्याख्यास्यामः। तद्यथा कुक्षेरप्रीडनमाहारेण हृदयस्यानवरोधः, पार्श्वयोरविपाटनम्, अनतिगौरवमुदरस्य प्रीडनमिन्द्रियाणां, क्षुत्पिपासोपरमः, स्थानासनशयनगमनोच्छ्वासप्रश्वास हास्यसङ्कथासु सुखानुवृत्तिः, सायं प्रातश्च सुखेन परिणमनं बलवर्णोपचयकरत्वं च इति मात्रावतो लक्षणमाहारस्य भवति। अमात्रावत्वं पुनर्द्विविधमाचक्षते, हीनम् अधिकं च। तत्र हीनमात्रमाहारराशिं बलवर्णोपचयक्षयकरमतृप्तिकरमुदावर्तकरमनायुष्यवृष्यमनौजस्यं शरीरमनोबुद्धीन्द्रियोपघातकरं सारविधमनमलक्ष्म्यावहमशीतेश्च वातविकाराणामायतनमाचक्षते। अतिमात्रं पुनः सर्वदोषप्रकोपणमिच्छन्ति कुशलाः। यो हि मूर्तानामाहारजातानां सौहित्यं गत्वा द्रवैस्तृप्तिमापद्यते, भूयस्तस्यामाशयगता वातपित्तश्लेष्माणोऽभ्यवहारेणातिमात्रेण अतिप्रपीड्यमानाः सर्वे युगपत्प्रकोपमापद्यन्ते। ते प्रकुपितास्तमेवाहारराशिमपरिणतमाविश्य कुक्ष्येकदेशमन्नाश्रिता विष्टम्भयन्तः सहसा वाप्युत्तराधराभ्यां मार्गाभ्यां प्रच्यावयन्तः पृथक् पृथगिमान् विकारान् अभिनिर्वर्तयन्ति अतिमात्रभोक्तुः। तत्र वातः शूलानाहाङ्गमर्दमुखशोषमूर्च्छाभ्रमाग्निवैषम्य पार्श्वपृष्ठकटिग्रहशिराकुञ्चनस्तम्भनानि करोति। पित्तं पुनर्ज्वरातिसारान्तर्दाह तृष्णामदभ्रमप्रलपनानि, श्लेष्मा तु छर्द्यरोचकाविपाकशीतज्वरालस्य गात्रगौरवाणि। न च खलु केवलमतिमात्रमेवाहारराशिम् आमप्रदोषकरमिच्छन्ति, अपि तु खलु गुरुरूक्षशीतशुष्कद्विष्टविष्टम्भि विदाहि अशुचि विरुद्धानामकाले चान्नपानानामुपसेवनं, कामक्रोधलोभमोहेर्ष्या ह्रीशोकमानोद्वेगभयोपतप्तमनसा वा यदन्नपानमुपयुज्यते तदपि आममेव प्रदूषयति। भवति चात्र मात्रयाप्यभ्यवहृतं पथ्यं चान्नं न जीर्यति, चिन्ताशोकभयक्रोध दुःखशय्या प्रजागरैः। तन्द्विविधमामप्रदोषमाचक्षते भिषजः विसूचिकाम् अलसकै च। तत्र विसूचिकामूर्ध्वै चाधश्च प्रवृत्तामदोषां यथोक्तरूपां विद्यात्।
अलसकमुपदेक्ष्यामः। दुर्बलस्याल्पाग्नेर्बहुश्लेष्मणो वातमूत्रपुरीषवेगविधारिणः स्थिरगुरुबहुरूक्षशीतशुष्कान्नसेविनस्तदन्नपानमनिलप्रपीडितम् श्लेष्मणा च विबद्धमार्गमतिमात्रप्रलीनमलसत्त्वान्न बहिर्मुखी भवति। ततश्छर्जति सारवर्जान्यामप्रदोषलिङ्गान्यभिदर्शयत्यतिमात्राणि। अतिमात्रप्रदुष्टाश्च दोषाः प्रदुष्टामबद्धमार्गास्तिर्यगच्छन्तः कदाचिदेव केवलमस्य शरीरं दण्डवत् स्तम्भयन्ति। ततस्तं दण्डालकमसाध्यं ब्रुवते। विरुद्धाध्यशनाजीर्णाशनशीलिनः पुनरामदोषमामविषमित्याचक्षते विषजः विषसदृशलिङ्गत्वात् तत्परमसाध्यम् आशुकारित्वाद्विरुद्धोपक्रमत्वाच्चेति। तत्र साध्यमामं प्रदुष्टमलसीभूतमुल्लेखयेदादौ पाययित्वा सलवणमुष्णं वारि ततः स्वेदनवर्तिप्रणिधानाभ्यामुपाचरेद् उपवासयेच्चैनं। विसूचिकायान्तु लङ्घनमेवाग्रे विरिक्तवच्चानुपूर्वी। आमप्रदोषेषु त्वन्नकाले जीर्णाहारं पुनर्दोषावलिप्तामाशयं स्तिमितगुरुकोष्ठमनन्नाभिलाषिणमभिसमीक्ष्य पाययेद्दोषशेषपाचनार्थमौषधमग्निसन्दुक्षणार्थं च। न त्वेवाजीर्णाशनम् आमप्रदोषदुर्बलो हि अग्निर्न युगपद्दोषमौषधमाहारजातं च शक्तः पक्तुम्। अपि चामप्रदोषाहारौषधविभ्रमोऽतिबलत्वादुपरतकायाग्निं सहसैवातुरमबलमतिपातयेत्। आमप्रदोषजानां पुनर्विकाराणामपतर्पणेनैवोपरमो भवति। सति त्वनुबन्धे कृतापतर्पणानां व्याधीनां निग्रहे निमित्तविपरीतमपास्यौषधमातङ्कविपरीतमेवावचारयेद्यथास्वम्। सर्वविकाराणामपि च निग्रहे हेतुव्याधिविपरीतमौषधमिच्छन्ति कुशलाः तदर्थकारी वा। विमुक्तामप्रदोषस्य पुनः परिपक्वदोषस्य दीप्ते चाग्नावभ्यङ्गास्थापनानुवासनं विधिवत् स्नेहपानै च युक्त्या प्रयोज्यं। प्रसमीक्ष्य दोषभेषज देशकालबलशरीराहारसात्म्य सत्त्वप्रकृतिवयसामवस्थान्तराणि विकारांश्च सम्यगिति। भवति चात्र आहारविध्यायतनानि चाष्टौ सम्यक् परीक्ष्यात्महितं विदध्यात्। अन्यश्च यः कश्चिदिहास्ति मार्गो हितोपयोगेषु भजेत तं च। अशितं खादितं पीतं लीढं च क्व विपच्यते एतत्त्वान् धीर पृच्छामस्तन्न आचक्ष्व बुद्धिमन्। इत्यग्निवेशप्रमुखैः शिष्यैः पृष्टः पुनर्वसुः आचचक्षे ततस्तेभ्यो यत्राहारो विपच्यते। नाभिस्तनान्तरै जन्तोरामाशय इति स्मृतः। अशितं खादितं पीतं लीढं चात्र विपच्यते। आमाशयगतः पाकमाहारः प्राप्य केवलं पक्वः सर्वाशयं पश्चाद्धमनीभिः प्रपद्यते। तत्र श्लोकः तस्य मात्रावतो लिङ्गं फलै चोक्तं यथायथम् अमात्रस्य तथा लिङ्गं फलै चोक्तं विभागशः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने त्रिविधकुक्षीयविमानं नाम द्वितीयोऽध्यायः।